नमस्ते। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः डॉक्टर मारार्जी। पाकिस्तान राष्ट्रे कोट्वादेशे बलूचिस्तान लिबरेशन आर्मी इति भीकरसङ्घः रेल्यानम् आक्रम्य सार्धचतुश्शतं यात्रिकान् निगृहीतवन्तः। तेषाम् आक्रमणे 6 पाकिस्तान सैनिकाः मृताश्च। यदि पाकिस्तान सेना सैनिककार्यक्रमान् अनुवर्तन्ते चेत् सर्वान् बन्धिजनान् हनिष्यन्ति इति भीषणमपि तीव्रवादिनः चक्रुः। कोट्टयं वैद्यकीयकलाशाला आतुरालये अनुवैद्यानां वस्त्रपरिवर्तनप्रकोष्ठे छायाग्राहियन्त्रं स्थापितवन्तं युवानं रक्षिपुरुषाः अगृह्णन्। अनसन जोसेफ् नामधेयः प्रशिक्षणानुवैद्यः स्वस्य जङ्गमदूरवाणीं वैद्युतोर्जप्रसारणव्याजेन तत्र निक्षिप्य गतः आसीत्। IT एक्ट् प्रभृतीनि आगस्कारिणी व्यवस्था रक्षिसेनया तं प्रति आरोपितश्च। अस्मिन् विद्याभ्यासवर्षे सर्वकारविद्यालयेषु छात्राणां संख्यायां 1,00,000 न्यूनता सन्तीति विद्याभ्यासमन्त्री श्री शिवन्कुट्टी प्रस्तावितवान्। जनसंख्यापरिमाणस्य न्यूनत्वमेव अस्य कारणमिति सः प्रास्तौत् च। धन्यवादः।